तव सच्चिदानन्दाः द्वितीयोऽसि प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वोऽस्तिष्ठति सर्वं जगदिदं त्वयैवेश्यते सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिना भूनोतिलो नभः त्वं चत्वारि त्वमगोणत्रयातीतः त्रयातीतः त्वन्देहत्रयातीतः त्वं प्राणत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् तव सद्वित्रयात्मनः त्वां योगिनोऽध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुः त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभोद्भवस्वरो पूर्वमुच्चार्य तदनन्तरा अनुस्वारः परतरः अभ्येन्दुलसिता तारेण रुद्धम् एतत्तव मनस्वरूपा पूर्वरूपम् अकारमध्यमरूपा अनुस्वारः सान्त्यरूपम् बिन्दुरुत्तररूपा संधानम् संहिता सन्धिः वैशाखने सविद्या गणकर्षिः ऋग्वेदायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशवङ्कुशधारिणः प्रपञ्चवरदं हस्ते विभ्रामोषकद्वयम् रक्तं लम्बोदरं शोर्पकर्णकं रक्तवासः रक्तबन्धानुलिप्तं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय ईलदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरनमोऽन्तये नमः एतदथर्वशिर्षंयोधीते त्वमं मधोयाय कल्पते सर्वविघ्नैर्न बाध्यते सर्वत्र सुखमेधते सर्वमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवते प्रार्थकामोक्षं च विन्दते इदमथर्वशीर्षमशिष्यायं देयम् यो यो यदि महादास्यति स पापीयान् भवति सहस्रावर्तनाद्यन्यं काममधीते तन्तमनेन साधये अनेन गणपतिमभिषिच्य दिशवाग्मे भवति चतुर्थ्यामनस्वं जपते स विद्यावान् भवति समेधावान् भवति स यशोवान् भवति यो मोदकसहस्रेण त्यजति